साहाय्यं कलशाम्बुधेर्वहति ते कामाक्षि मन्दस्मितं शोभामोष्ठरुचां च विद्रुमभुवाम् एतद्भिदां ब्रूमहे। एतस्मादुदितं पुरा किल पपौ शर्वः पुराणः पुमान् एतन्मध्यसमुद्भवां रसयते माधुर्यरूपां सुधाम्। उत्तुङ्गस्तनकुम्भशैलकटके विस्तारे कस्तूरिका पत्रश्रीजुषि चञ्चलास्मितरुचः कामाक्षि ते कोमलाः सन्ध्यादीधितिरञ्जिता इव मुहुः सान्द्राधरज्योतिषा व्यालोलामलशारदाभ्रशकलव्यापारमातन्वते। क्षीरं दूरत एव तिष्ठतु कथं वैमल्यमात्रादिदम् मातस्ते सह पाठवीधिमयतां मन्दस्मितैर्मञ्जुलैः किञ्चेयन्तु भिदास्ति दोहनवशात् एतत्तु सञ्जायते। कामाक्षि स्वयमर्धितं प्रणमता एतत्तु दोदुह्यते। कर्पूरैरमृतांशुभिर्जननि ते कान्तैश्च चन्द्रातपैः मुक्ताहारगुणैर्मृणालवलयैः मुग्धस्मितश्रीरियम् श्रीकाञ्चीपुरनायिके समतया संस्तूयते सज्जनैः तत्तादृङ् मम तापशान्तिविधये किं देवि मन्दायते। मध्ये गर्भितमञ्जुवाक्यलहरी माध्वीझरी शीतला मन्दारस्तबकायते जननि ते मन्दस्मितांशुच्छटा यस्या वर्धयितुं मुहुर्विकसनं कामाक्षि कामद्रुहो वल्गुर्वीक्षणविभ्रमव्यतिकरो वासन्तमासायते। बिम्बोष्टद्युतिपुञ्जरञ्जितरुचिस्त्वन्मन्दहासच्छटा कल्याणं गिरिसार्वभौमतनये कल्लोलयत्वाशु मे पुल्लन्मल्लिपिनद्धहल्लकमयी मालेवया पेशला श्रीकाञ्चीश्वरि मारमर्दितुरुरो मध्ये मुहुर्लम्बते। बिभ्राणाशरदभ्रविभ्रमदशां विद्योतमानाप्यसौ कामाक्षि स्मितमञ्जरी किरति ते कारुण्यधारारसम् आश्चर्यं शिशिरीकरोति जगतीम् आलोक्य चैनामहो कामं खेलति नीलकण्ठहृदयं कौतूहलान्दोलितम्। प्रेङ्खत्प्रौढकटाक्षकुञ्जकुहरेष्वत्यच्छगुच्छायितं वक्त्रेन्दुच्छविसिन्धुवीचिनिचये फेनप्रतानायितं नैरन्तर्यविजृम्भितस्तनतटे नैचोलपट्टायितं कल्माषं कबलीकरोतु मम ते कामाक्षि मन्दस्मितम्। पीयूषं तव मन्धरस्मितमिति व्यर्थैव सा पप्रथा कामाक्षि ध्रुवमीदृशं यदि भवेदेतत्कथं वा शिवे मन्दारस्य कथालवं न सहते
मध्नाति मन्दाकिनीम् इन्दुं निन्दति कीर्तितेऽपि कलशी पाथोऽधिमेष्यायते विश्वेषां नयनोत्सवं वितनुतां विद्योततां चन्द्रमा विख्यातो मदनान्तकेन मुकुटिमध्ये च सम्मान्यताम् आह किं जातमनेन हाससुषमाम् आलोक्य कामाक्षि ते कालङ्कीमवलम्बते खलु दशां कल्माषहीनोऽप्यसौ।